शिव अष्टोत्तरशतनामावलि ॐ शिवाय नमः ॐ महेश्वराय नमः ॐ शाम्भवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः ॐ कपद्दिने नमः ॐ नीलालोकिताय नमः ॐ शकराय नमः ॐ विष्णुवल्लभाय नमः ॐ सिपिविष्टाय नमः ॐ अम्बिकानादाय नमः ॐ श्रीकण्ठाय नमः ॐ भक्तवत्सलाय नमः ॐ भवाय नमः ॐ

य नमः ॐ गङ्गाधराय नमः ॐ ललाटाक्षाय नमः ॐ कालकालाय नमः ॐ कृपानिधये नमः ॐ भीमाय नमः ॐ परुहस्ताय नमः गपानाय नमः ॐ जठाधराय नमः ॐ कैलासवासिने नमः ॐ कवचिने नमः ॐ त्रिपुरान्तकाय नमः ॐ रुशाङ्काय नमः ॐ ृषाभारूढाय नमः ॐ भष्मोद्धूलितविग्रहाय नमः ॐ सामप्रियाय नमः ॐ स्वरमायाय नमः ॐ रयिमूर्तय नमः ॐ अनीश्वराय नमः य नमः ॐ परमात्मने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ हवशे नमः ॐ यज्ञमयाय नमः ॐ सोमाय नमः ॐ पञ्चवक््राय नमः सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनाथाय नमः ॐ प्रजापतये नमः ॐ हिरण्यरेतसे नमः ॐ दुर्दर्शे नमः ॐ गिरीशाय नमः ॐ गिरिशाय नमः ॐ अनगाय नमः ॐ भुजङ्गभूषणाय नमः ॐ भर्गाय नमः ॐ गिरिधन्वने नमः ॐ गिरिप्रियाय नमः ॐ कृत्तिवाससे नमः ॐ पुरारातये नमः ॐ भगवते नमः ॐ प्रमदादिफाय नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मतनवे नमः ॐ जगद्व्यापिने नमः ॐ जगद्गुरवे नमः ॐ व्योमकेशाय नमः ॐ महासेनजनकाय नमः ॐ चारुविक्रमाय नमः ॐ रुद्राय नमः ॐ भूतपतये नमः ॐ स्थानवे नमः ॐ अहिर्भूज्ञाय नमः ॐ दिगम्बराय नमः ॐ अष्टमूर्तये नमः अनेकात्मने नमः ॐ सात्विकाय नमः ॐ शुद्धविग्रहाय नमः ॐ शाश्वताय नमः ॐ खण्डपरसवे नमः ॐ अजाय नमः पासविमोचकाय नमः ॐ मृढाय नमः ॐ वसुपतये नमः ॐ देवाय नमः ॐ महादेवाय नमः ॐ अव्ययाय नमः ॐ हरये नमः ॐ कुशदन्तविदे नमः ॐ अव्यग्राय नमः ॐ दक्षध्वराहराय नमः ॐ हराय नमः ॐ भगनेत्राभिधे नमः ॐ अव्यक्ताय नमः ॐ सहस्राक्षाय नमः ॐ सहस्रपादे नमः ॐ अपवर्गप्रदाय नमः ॐ अनन्ताय नमः ॐ तारकाय नमः परमेश्वराय नमः इति श्रीशिवाष्टोत्तरशतनामावलिः समाप्तः